अथ श्री अनखाकवचाष्टकं शिरो मे अनका पातु भालं मे दत्तमिनी ब्रूमद्यं योगिनी पातु नेत्रे पातु सुदर्शयनि नासारन्ध्रद्वये पातु योगी भक्तवत्सला मुखं मे मधुवाख्यातु दत्तचित्तविहारिणी त्रिकण्ठी पातु मे कण्ठं वाचं वाचस्पतिप्रिया स्कन्धौ मे त्रिगुणा पातु भुजौ कमलधारिणी करौ सेवार्ता पातु हृदयं मन्दहासिनी उदरम् अन्नदा पातु स्वयज्ञानाभिमण्डलं कमनीया कटी पातु गुह्यं गुह्योश्वरी सदा ऊरु मे पातु जाननी जेणुकेष्टदा पादो पादस्थिता पातु पुत्रदा वैखिलं स्वपू वामगा पातु वामाङ्ग दक्षाङ्ग गुरुकामिनी गृहं गुरु मे गृहिणी बायो सर्वात्मिकावतु त्रिकाले सर्वदा रक्षेत् पतिशुश्रोणोत्सुका जाया मे दत्त वामाङ्गी अष्टपुत्रा सुतोऽवतु गोत्रमत्री स्नुषा रक्षेद् अनघा भक्तरक्षणी यः पठेदनघा कवचं नित्यं भक्तियुतो नरः तस्मै भवत्यनघम्बा वरदा सर्वभाग्यदा वरदा सर्वभाग्यदा वरदा सर्वभाग्यदा इति श्री अनघाकवचाष्टकं सम्पूर्णम्